अथ क्षमापनम् आवाहनम् न जानामि न जानामि तवार्चनम् पूजाम् चैव न जानामि क्षमस्व परमेश्वर अन्यथा शरणम् नास्ति त्वमेव शरणम् मम तस्मात्कारुण्यभावेन रक्षस्व परमेश्वर गतम् पापम् गतम् दुःखम् गतम् दारिद्र्यमेव च आगतः सुखसम्पत्तिः पुण्योऽहम् तव दर्शनम् मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् सुरेश्वर यत्पूजितं मया देव परिपूर्ण मे यदक्षरम् पदभष्टं मात्राहीनम् च तत्सर्वं तत्सर्वम् क्षम्यताम् देव प्रसीद परमेश्वर अपराध क्रियन्ते हरनिशं मया दासोऽयमिति माम् मत्वा क्षमस्व परमेश्वर त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणम् त्वमेव त्वमेव सर्वम् मम देव देव कायेन वाचा मनसेन्द्रियेर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवायेति समर्पयामि ॐ भूर्भुवः स्वः भगवते साम्ब सदाशिवाय नमः क्षमापनपूर्वकम् प्रार्थनापूर्वक नमस्कारान् समर्पयामि नमः पार्वतीपतये हर हर महादेव हर